अथ श्री तुलसी अष्टोत्तरशतनामावलिः। ॐ श्री तुलस्यै नमः। ॐ नन्दिन्यै नमः। ॐ देव्यै नमः। ॐ शिखिन्यै नमः। ॐ धारिण्यै नमः। ॐ धात्र्यै नमः। ॐ सावित्र्यै नमः। ॐ सत्यसन्धायै नमः। ॐ कालहारिण्यै नमः। ॐ गौर्यै नमः। ॐ देवगीतायै नमः। ॐ द्रवीयस्यै नमः। ॐ पद्मिन्यै नमः। ॐ सीतायै नमः। ॐ रुक्मिण्यै नमः। ॐ प्रियभूषणायै नमः। ॐ श्रेयस्यै नमः। ॐ श्रीमत्यै नमः। ॐ मान्यायै नमः। ॐ गौर्यै नमः। ॐ गौतमार्चितायै नमः। ॐ त्रेतायै नमः। ॐ त्रिपथगायै नमः। ॐ त्रिपादायै नमः। ॐ त्रैमूर्त्यै नमः। ॐ जगत्त्रयायै नमः। ॐ त्रासिन्यै नमः। ॐ गोत्रिण्यै नमः। ॐ गात्रियायै नमः। ॐ गर्भवारिण्यै नमः। ॐ शोभनायै नमः। ॐ समायै नमः। ॐ द्विरदायै नमः। ॐ आराध्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ महाविद्यायै नमः। ॐ गुह्यविद्यायै नमः। ॐ कामाक्ष्यै नमः। ॐ कुलायै नमः। ॐ श्रियै नमः। ॐ भूम्यै नमः। ॐ भवित्र्यै नमः। ॐ सावित्र्यै नमः। ॐ सर्ववेदविदाम्वरायै नमः। ॐ शङ्खिन्यै नमः। ॐ चक्रिण्यै नमः। ॐ चारिण्यै नमः। ॐ चपलेक्षणायै नमः। ॐ पीताम्बरधरायै नमः। ॐ प्रोतसोमायै नमः। ॐ सौरसायै नमः। ॐ अक्षिण्यै नमः। ॐ अम्बायै नमः। ॐ सरस्वत्यै नमः। ॐ संश्रयायै नमः। ॐ सर्वदेवत्यै नमः। ॐ विश्वाश्रयायै नमः। ॐ सुगन्धिन्यै नमः। ॐ सुवासनायै नमः। ॐ वरदायै नमः। ॐ सुश्रोण्यै नमः। ॐ चन्द्रभागायै नमः। ॐ यमुनाप्रियायै नमः। ॐ कावेर्यै नमः। ॐ मणिकर्णिकायै नमः। ॐ अर्चिन्यै नमः। ॐ स्थायिन्यै नमः। ॐ दानप्रदायै नमः। ॐ धनवत्यै नमः। ॐ शोच्यमानसायै नमः। ॐ शुचिन्यै नमः। ॐ श्रेयस्यै नमः। ॐ प्रीतिचिन्तेक्षण्यै नमः। ॐ विभूत्यै नमः। ॐ आकृत्यै नमः। ॐ आविर्भूत्यै नमः। ॐ प्रभाविन्यै नमः। ॐ गन्धिन्यै नमः। ॐ स्वर्गिन्यै नमः। ॐ गदायै नमः। ॐ वेद्यायै नमः। ॐ प्रभायै नमः। ॐ सारस्यै नमः। ॐ सरसिवासायै नमः। ॐ सरस्वत्यै नमः। ॐ शरावत्यै नमः। ॐ रसिन्यै नमः। ॐ कालिन्यै नमः। ॐ श्रेयोवत्यै नमः। ॐ यामायै नमः। ॐ ब्रह्मप्रियायै नमः। ॐ श्यामसुन्दरायै नमः। ॐ रत्नरूपिण्यै नमः। ॐ शमनिधिन्यै नमः। ॐ शतानन्दायै नमः। ॐ शतद्युतये नमः। ॐ शितिकण्ठायै नमः। ॐ प्रयायै नमः। ॐ धात्र्यै नमः। ॐ श्रीवृन्दावन्यै नमः। ॐ कृष्णायै नमः। ॐ भक्तवत्सलायै नमः। ॐ गोपिकाक्रीडायै नमः। ॐ हरायै नमः। ॐ अमृतरूपिण्यै नमः। ॐ भूम्यै नमः। ॐ श्रीकृष्णकान्तायै नमः। ॐ श्रीतुलस्यै नमः। इति श्री तुलसी अष्टोत्तरशतनामावलिः सम्पूर्णम्।